योऽपाम्बुष्टम् वेद पुष्पवान् प्रजावान् वसुमान् भवते चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् वसुमान् भवति य एवम् वेद योऽपामायतनम् वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनम् वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवम् वेद योऽपामायतनम् वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद योऽपामायतनम् वेद आयतनवान् भवति अतो वै तपन्नपामायतनम् आयतनवान् भवति योऽमश्यतपत आयतनम् वेद आयतनवान् भवति आपो वा अमश्यतपत आयतनम् आयतनवान् भवति य एवम् वेद योऽपामायतनम् वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनम् वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवम् वेद योऽपामायतनम् वेद अमायतनवान् भवति आयतनवानिदम् भवति आयतनम् वेदनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवै नक्षायतनवायतनवति आयतनम् भवति एवम् वेद आयतनवामायतनीम् वेद वै चन्द्रमसायतनी आयतनवान् भवति आयतनम् आयतनवान् भवति यः पर्जन्यस्यायतनम् वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवम् वेद योऽपामायतनम् वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरम् योऽपाम्बुष्टम् वेद पुष्पवान् प्रजावान् वसुमान् भवते चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् वसुमान् भवति य एवम् वेद योऽपामायतनम् वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनम् वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवम् वेद योऽपामायतनम् वेद भवति यत्संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवम् वेद योऽप्सुनावम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसस्य पाहिने नमो वयम् वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातो कुबेराय वै श्रवणाय महाराजाय नमः।